ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोतशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या त इषस्य पतमा शिवं बभूवते धनुः। शिवाचरव्या या तव तया नो रुद्रमुडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः। यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे। यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्घ्रित्रतां कुरु माहिगुंसे पुरुषं जगतो। शिवेन वचसा त्वा गिरिसाच्छा वदामसि। यदा नः सर्वमिज्जगत यक्ष्मगुं सुमना असतु। अध्यवोचदधिवक्ता प्रथमो दैव्यो विशकु। अहीगुश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवत बभ्रुस्सु मङ्गलः। ये चेमागुं रुद्रा अभितो दुःखिश्रिताः सहस्रशो वैशागुं हेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्झ्यां। याश्च ते हस्तैषवपराथा भगवो वपा। अवतत्यदनुस्त्वगुं सहस्राक्षसिते शुधे। निशीर्य शल्याणां मुखा शिवो नः सुमना भवा। विज्यं धनुःकपद्धिनो विशल्यो बाणवागुम् उताम्। अनेशन्नस्येषव आभुरस्य निसङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुदिस्तवारे अस्मन्निदेहितं। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सस्पिञ्जराय त्विषीमते पतीनां पतये नमो। नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो नमो। हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय तताविने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो नमो। रोहितायस्तपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो। नम उच्छैर्घोषाय क्रन्दं नम उच्छैर्घोषाय क्रन्दयते पत्तीनां पतये नमो। नमः कृष्णपीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमः ककुभाय निशङ्किने एस्तेनानां पतये नमो। नमो निशङ्किन इषुतिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो। नमो निचेरवे परिचरायारण्याणां पतये नमो। नमः श्रुकाविभ्यो जिगागुं सद्यो मुष्णतां पतये नमो। नमोऽसि मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो। नम विष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमध्यो धन्वाविभ्यश्च वो नमो। नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो। नम आयश्चद्यो विश्र्यद्भ्यश्च वो नमो। नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो। नम आसीनेभ्यश्च यानेभ्यश्च वो नमो। नमः स्वपद्यो जग्रद्भ्यश्च वो नमो। नमस्तिष्ठद्यो दावद्भ्यश्च वो नमो। नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो। अश्वेभ्यो अश्वपतिभ्यश्च वो नमः।
नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्य नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गुस्सेभ्यो गुस्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो घनेभ्यो घनपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारिभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निशारेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्धिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्टमाय शेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वणे च नमो अग्र्याय च प्रथमाय च नम आसवे शाजिराय च नमः सेघ्र्याय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्बाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुसेनाय च सुरताय च नमः सूराय च वविन्दते च नमो वर्मिने च वरूदिने च नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने शेषुधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽध्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः सस्भ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपगुरमानाय च विघ्नते च नम आखिदते च प्रखिदते च नमो वक्खिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः
द्रापे अन्धसस्पते दरिद्रन्नेललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चना ममतो या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृडजीवसे इमागुं रुद्राय तवसे कबद्धिने क्षयद्वीराय प्रवरामहे मतिं यदा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनूमयस्कृधिक्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जय पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते घोघ्नवतपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यदा च नः शर्म यच्चद्विवरः स्तुहि श्रुतं गत्तसदैयुवानं मृगन्नभेममुपहन्तुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिनो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मीडुष्टमसि वतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराचीनामुखाकृतिं सहस्राणि सहस्रसो ये रुद्रा अधिभूम्यां तेषाहुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवासिति कण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासिति कण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशक्कबद्धिनः ये अन्नेषु विव्यध्यन्ति पात्रेषु पिबतो जनानो ये पदां पतिरक्षय ऐलवृधा यव्युधः ये तीर्थानि प्रचरन्तु शुकावन्तो निशङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याय्ये एन्तरिक्षे ये दिव्येषामन्नं वातो वर्षविश्वस्तेभ्यो दश प्रासेर्दश दक्षिणा दश प्रतीशेर्दशोदीशिर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं जिस्मो यश्च नो द्वेष्टितं वो जम्बे ददामि त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात्योर्मुक्षीयमामृतातु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुसुदन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा आमहेशौ मनसाय रुद्रन्नमोभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववे एष जोयगुं शिवाभिमर्शिनः एते सहस्रमयतं पाशा मृत्यो मत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वैजामहे मृत्यवे स्वाहा प्राणानां घ्रन्दिरचिरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः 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 ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतश्च मे सुरश्च मे श्लोकश्च मे श्रावश्च मे सुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आरीतञ्च मे वाक्च मे मनश्च मे सुक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुं च मे शरीराणि च मे ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे मश्च मे जयमा च मे महिमा च मे बदिमा च मे प्रतिमा च मे
वर्ष्मा च मे द्रागुया च मे वृद्धं च मे वृद्ध्यश्च मे सत्यं च मे सिद्धा च मे जगच्च मे धनं च मे वशश्च मे तिशश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनुष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भूषश्च मे सुगं च मे सुपदं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे चञ्च मे मयश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविडं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे दुतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातं च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्क्ष मे सुनृता च मे पयश्च मे रसश्च मे कृतञ्च मे मधुश्च मे सग्दिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे उदुद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतुश्च मे कूयवाश्च मे अन्नञ्च मे क्षुच मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्घाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे त्रिपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे विरुदश्च मे ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुस मे वसतिश्च मे कर्मच मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च म इन्दश्च मे सोमश्च म इन्दश्च मे सविता च म इन्दश्च मे सरस्वती च म इन्दश्च मे पूषा च म इन्दश्च मे बृहस्पतिश्च म इन्दश्च मे मित्रश्च म इन्दश्च मे वरुणश्च म इन्दश्च मे त्वष्टा च म इन्दश्च मे धाता च म इन्दश्च मे विष्णुश्च म इन्दश्च मे शनो च म इन्दश्च मे मरुतश्च म इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च म इन्दश्च मे अन्तरिक्षं च म इन्दश्च मे द्यौश्च म इन्दश्च मे दिशश्च म इन्दश्च मे मूर्धा च म इन्दश्च मे प्रजापतिश्च म इन्दश्च मे अगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च मपागुंसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृदुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्ण्याश्च मे सुषश्च मे सवसाश्च मे ग्रावाणश्च मे स्वरवच्चमुर्वाश्च मे दिसवणे च मे द्रोणकलशश्च मे वायुव्यानि च मे पूतवृश्च म आदवनीयश्च म आग्नेयेन्द्रञ्च मे हवृद्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाश्च मे पशिताश्च मे वपृतश्च मे स्वगाकारश्च मे अग्निश्च मे कर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे शमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोदिश्च मे यज्ञेन कल्पन्तामृश्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मृतञ्च मे व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्सा च मे त्रयविश्च मे त्रयवी च मे दित्यवार्च मे दित्यौही च मे पञ्चाविच्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवार्च मे तुर्यविः च मे पष्टवार्च मे पष्टविः च मक्षा च मे वसा च मे ऋषवश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुर् यज्ञकल्पतागस्रोत्रै यज्ञकल्पतां मनो यज्ञकल्पतां वा यज्ञकल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुरश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेऽष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च कतश्च शिवश्च मूर्धा च व्यश्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च
इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्तामदानि सुगुंस सद्विश्वे देवासूक्तवाच पृथ्वीमातर्मामाहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्तिः शान्तिः शान्तिः।